दशकमार भगवान् विराट् स्वरूपवर्णनम् एवं चतुर्दश जगन्मयदा पादालमीश तव पादतलं वदन्ति पादोर्ध्वेशमपि देवरसातलं ते दे। गुल्भद्वयं खलु महातलमद्भुदात्मन् जङ्घे तलातलमधो सुतलं जजानु किञ्जोरुभागयुगलं विदलातले द्वे क्षोणीतलं जघनमम्बरमङ्गनाभिः पक्षश्च चक्रनिलयस्तव शक्रबाणे ग्रीवामघस्तव मुखं जघनस्तवस्तु कालं शिरस्तव समस्तमयस्य सत्यम् एवं जगन्मयतनो जगदासिधैरभि अन्यैर्निबद्धव पुषे भगवन्नमस्ते त्वद्ब्रह्मरन्ध्रपदमीश्वरविश्वकन्धा चन्धांसि केशवखनास्तव केशपाशाः उल्लासिचिल्लियुगलं द्रुपिणस्य गेहं पष्माणि रात्रिदिवसौ सविदा जनेत्रे निश्चेषविश्वरजना च कडाक्षमोक्षः कर्णौ दिशोषियुगलं दवनासि गे द्वे लोहत्रभेज भगवन्नधरोत्तरोष्टौ तारागणाश्च दशनाशमनश्च शमनश्च मायाविलासकसिदं श्वसिदं समीरो जिह्वाजलं वजनमीशकुन्दपङ्क्तिः सिद्धादयस्वरगणामुकरन्ध्रमग्निः देवा भुजास्तनयुगं तव धर्मदेवः पृष्टं दु अधर्मैक देवमनःसुधांशुः अव्यक्तमेव हृदयाम्बुजमम्बुजाक्ष कुक्षित्समुद्रनिवकावसनं दुसन्धे शेफप्रजापदिरसो वृषणौ जित्रः श्रोणीस्थलं मृगगणा पदयोन्नकास्ते हस्तुष्ट्रसैन्धवमुखागमनं दुकालः पिप्रादिवर्णभवनं वदनाब्जबाहु चारुरु युक्मचरणं करुणाम्बुधेदे संसारचक्रमयि चक्रधरक्रियास्ते ीर्यं महासुरगणोऽस्ति कुलानि शैलाः नाड्यस्तरिसमुदयस्तरवश्चरोमीयादिदं स्वपुरनिर्वचनीयमीशा ईदृग्जगन्मयवपुस्तव कर्म भाजां कर्मावसानसमये स्मरणीयमाहुः तस्यान्दनात्मवपुषे विमलादे पादालयाधिभ नमोऽस्तु निरुन्धिरोगान्